प्रधानमंत्री नरेंद्र मोदी अद्य राज्यसभायां राष्ट्रपतेः अभिभाषणे धन्यवादप्रस्तावमालक्ष्य चर्चायाः उत्तरं दद्यात्। वर्तमानस्य आयव्ययपत्रकसत्रस्य कार्यदिवसः एकदिनार्थम् अभिवृद्धः। उत्तराखंड विधानसभायां समान नागरिक संहिता विधेयके चर्चा अद्यापि प्रवर्तेत। चर्चायाः अनन्तरं मुख्यमंत्री धामीः विधेयकं पारितं कर्तुम् उपस्थापयेत् प्रस्तावम्। बांग्लादेशस्य विदेशमन्त्री हसन महमूद इत्येषः अद्य विदेशमन्त्रिणा डॉ एस जयशंकरेण सह कुर्यात् द्विपक्षीयां वार्तां। परस्परं सहयोगवर्धनाय भवेत् चर्चा। संयुक्तराज्यामेरिकायाः पूर्वराष्ट्रपतेः डोनाल्ड ट्रम्प इत्यस्य समस्याः अभिवृद्धाः। कैपिटल हिल प्रकरणे प्रवर्तेत वादश्रवणम्। न्यायालयेन ट्रम्प इत्यस्य विधिप्रतिरक्षाकथनं निरस्तं कृतम्। भारतेन आईसीसी अंडर-19 इत्यस्यां क्रिकेट विश्वचषक प्रतियोगितायाम् अन्त्यचक्रे अर्जितं स्थानम्। रोमाञ्चयुतायां स्पर्धायाम् आयोजकं दक्षिणाफ्रीकादलं स्तोभद्वयेन पराभूतम्। अभिवादये, अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। वित्तसङ्कल्पसत्रस्य षष्ठे दिने अद्य प्रश्नकालावधौ द्वयोः अपि सदनयोः अनेकेषां महत्त्वपूर्णानां प्रश्नानाम् उत्तराणि सम्बद्धमन्त्रिभिः प्रदास्यन्ते। अत्र क्रमे लोकसभायाम् अद्य जम्मूकश्मीरस्य अन्तरिमवित्तपत्रम् अधिकृत्य चर्चा समाचरेत्। सममेव जम्मूकश्मीरस्य अनुदानपराः अभियाचनाः चर्चिष्यन्ते, अभ्युपगमनार्थं च प्रस्तोष्यन्ते। तत्रैव राज्यसभायां राष्ट्रपतेः अभिभाषणे धन्यवादप्रस्तावम् अधिकृत्य चर्चा अनुवर्तिष्यते। अत्रान्तरे प्रधानमंत्री नरेंद्र मोदी राज्यसभायां राष्ट्रपतेः अभिभाषणे धन्यवादप्रस्तावम् अधिकृत्य समाचरितायाः चर्चायाः उत्तरं प्रकाशयेत् इति अनुमीयते। एतदतिरिच्य उच्चसदने अन्तरिमकेन्द्रीयवित्तपत्रे चर्चा प्रस्ताविता अस्ति। सममेव केन्द्रशासितप्रदेशस्य जम्मूकश्मीरस्य अन्तरिमवित्तपत्रे अपि चर्चा प्रस्ताविता अस्ति। तावत् गतदिने राज्यसभायाम् ऐषमः संविधानानुसूचित जनजाति आदेश संशोधन विधेयकम् अथ संविधानानुसूचित जाति जनजाति आदेश संशोधन विधेयकं चर्चायाः अनन्तरं ध्वनिमतेन पारितं सञ्जातम्। ह्यः उत्तराखण्डराज्याय अतीव विशिष्टः संसिद्धः। उत्तराखण्डस्य मुख्यमंत्री पुष्कर सिंह धामी इत्यसौ विधानसभायाम् ऐषमः समान नागरिकसंहिता विधेयकं प्रस्तुतवान्। पुष्कर सिंह धामी इत्यसौ भारतस्य संविधानस्य प्रतिलिपिं गृहीत्वा सदनं सम्प्राप्तवान्। सम्प्राप्तसदनं मुख्यमन्त्रिणम् उद्दिश्य विपक्षः निरन्तरं प्रस्तुतस्य समान नागरिकसंहिता विधेयकस्य विषये प्रश्नान् समुत्थाप्य विधेयकस्य एतस्य विशेषतः अध्ययनं कर्तुं समयम् अपि याचितवान्। एतन्मध्ये तत्र विधानसभायां कोलाहलकारणात् ह्यः अपराह्णे 2 वादने एव सदनस्य कार्यजातं स्थगितीकृतम्। यद्यपि विधेयकप्रस्तुतेः पूर्वं मुख्यमंत्री धामी इत्यसौ उक्तवान् यत् विधेयके हि एतस्मिन् सर्वेषाम् एव धर्माणां सर्वेषाम् एव वर्गाणां च गणना कृता अस्ति इति। उत्तराखण्डं वस्तुतः देशस्य प्रथमं राज्यं यत् समान नागरिकसंहितायाः प्रारूपमात्रम् आनयति। एवं सम्पूर्णस्य देशस्य दृष्टिः उत्तराखण्डं प्रति एव संलग्ना इति ध्येयास्पदम्। ध्येयं तु एतदपि अस्ति यत् तथ्यं समान नागरिकसंहितायाः क्रियान्वयनार्थं मुख्यमंत्री पुष्कर सिंह धामी इत्यसौ न्यायमूर्तेः रंजना प्रकाश देसाई इत्यस्याः अध्यक्षतायां प्रायः वर्षद्वयपूर्वमेव 5 सदस्यीय विशेषज्ञसमितिं घटितवान् आसीत्। अद्य तावत् उत्तराखण्ड विधानसभायां विधेयके चर्चा प्रवर्तेत। चर्चायाः च अनन्तरं मुख्यमंत्री धामी इत्यसौ विधेयकं पारितं कर्तुं प्रस्तावं कुर्यात् इति। प्रधानमंत्री नरेंद्र मोदी गोवा राज्ये ऐषमः भारतोर्जा सप्ताहम् उद्घाटितवान्। एतत्तु स्पष्टमेव यत् प्रधानमन्त्रिणः अवधानम् ऊर्जाक्षेत्रे भारतम् आत्मनिर्भरं कर्तुम् अस्ति।
एतस्यामेव दिशि गतमङ्गलवासरात् फेब्रुवरी मासस्य 9 दिनाङ्कं यावत् गोवा राज्ये भारतोर्जा सप्ताहः आयोज्यमानः अस्ति। वस्तुतः देशस्य एषा तादृशी ऊर्जा प्रदर्शिनी किं वा सम्मेलनमस्ति यत्र सम्पूर्णम् ऊर्जाक्षेत्रम् एकं मञ्चं प्राप्नोति। एतेन भारतस्य ऊर्जाक्षेत्रीयानि लक्ष्यानि अपि उत्प्रेरकरूपाणि भवेयुः। भारतोर्जा सप्ताहस्य प्रमुखम् उद्देश्यं नवोद्यमिनां प्रोत्साहनम् अथ ऊर्जामूल्यशृङ्खलायां तेषाम् एकीकरणम् अस्ति। एतस्मिन् आयोजने अनेकेषां देशानाम् ऊर्जामन्त्रिणः उपस्थिताः। एतत् क्षेत्रीयानां च 35,000 जनानाम् अत्र सहभागिता अस्ति। कार्यक्रमे 900 प्रदर्शकाः प्रदर्शनीम् आदाय उपस्थिताः सन्ति, येषु केनडा, जर्मनी, नीदरलैण्ड, रशिया, ब्रिटेन, संयुक्तराज्य अमेरिका देशाः अन्यतमाः सन्ति। तत्रैव देशस्य सूक्ष्म-लघु-मध्यमोद्योगेभ्यः ऊर्जाक्षेत्रे कृतानां नवाचाराणां प्रदर्शनं कृतम्। विशेषरूपेण तत्र मेक इन इंडिया पवेलियन इत्यस्य अपि आयोजनं कृतम्। एतस्मिन् अवसरे प्रधानमन्त्री स्वीये सम्बोधने अवदत् यत् भारतम् ऊर्जाप्रयोगे विश्वस्मिन् तृतीयं बृहत्तमं राष्ट्रमस्ति। भारते वर्तमानस्थितौ प्रतिदिनं 90 मिलियन् बैरल परिमिता ऊर्जा अपेक्षिता भवति, परम् आगामिषु 20 वर्षेषु एषा अपेक्षा द्विगुणिता भवितुमर्हति। अथ भारतमपि स्वीयाम् ऊर्जोत्पादनक्षमतां सततं वर्धयत् अस्ति। पिछले कुछ वर्षों में भारत में बायोफ्यूल्स का एडॉप्शन तेजी से बढ़ा है। 10 साल पहले हमारे यहाँ पेट्रोल में इथेनॉल की ब्लेंडिंग 1.5% के आसपास थी। 2023 में ये 12% से अधिक हो गई है। इससे लगभग 42 मिलियन मैट्रिक टन कार्बन एमिशन घटा है। हम 2025 तक पेट्रोल में 20% इथेनॉल ब्लेंडिंग करने के लक्ष्य पर काम कर रहे हैं। आप में से कई लोग जानते होंगे, पिछले इंडिया एनर्जी वीक के दौरान ही भारत ने 80 से ज्यादा रिटेल आउटलेट्स पर 20% इथेनॉल ब्लेंडिंग की शुरुआत की थी। अब हम देश के 9,000 आउटलेट पर यही काम कर रहे हैं। तत्रैव केन्द्रीयः पेट्रोलियम प्राकृतिकेन्धन मंत्री हरदीप सिंह पुरी उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे भारतं वैश्विकार्थव्यवस्थायै विकासकेन्द्रम् अथ वैश्विकोर्जायै आपूर्तिकेन्द्रं जायमानम् अस्ति इति। इतः पूर्वं प्रधानमन्त्री नरेन्द्र मोदी गोवा नगर्याम् ONGC सी सर्वाइवल सेंटर इत्याख्यं केन्द्रं समुद्घाटितवान्। केन्द्रमेतत् वैश्विकमानकानाम् अनुरूपम् अद्वितीयसमुद्रगतजीवनस्य विषये प्रशिक्षणकेन्द्रत्वेन विकसितमस्ति। अत्र प्रतिवर्षं 10,000तः 15,000 संख्याकाः कर्मचारिणः प्रशिक्षणं प्राप्तुं शक्नुवन्ति। एतेन तावत् असम्यक् ऋतुवातावरणादिस्थितिषु नियन्त्रिताभ्यासमाध्यमेन प्रशिक्षुजनानां समुद्रगतजीवनकौशलस्तरे संवर्धनम् अधिकं सम्भवेत्। किं वा सम्भाव्याभ्यः आपदाभ्यः सुरक्षितावस्थितयेः संभावना एतेन इतोपि संवर्धिता स्यात्। प्रधानमन्त्री नरेन्द्र मोदी एतस्य केन्द्रस्य तावत् वैशिष्ट्यम् अवलोकितवान् अथ च तत्रत्य कर्मचारिभिः सह संवादं संसाध्य यथापेक्षं सूचनां च अवाप्तवान्। बांग्लादेशस्य विदेशमन्त्री डॉक्टर हसन महमूद इत्येषः भारतयात्रायाम् अस्ति। हसन महमूद इत्यस्य एषा तावत् प्रथमा आधिकारिकी भारतीया यात्रा अस्ति। सः अद्य राजधान्यां नवदिल्ल्यां विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण सह द्विपक्षीयां वार्तां कुर्यात्। द्विपक्षीय उपवेशने देशयोः मिथः व्यापारसम्पर्कोर्जा सहयोगान् समेत्य विविधेषु क्षेत्रीयेषु वैश्विकप्रकरणेषु च चर्चा सम्भाव्यते। स्वीय भारत प्रवासावधौ बांग्लादेशस्य विदेशमन्त्री अन्येषु अपि उपवेशनेषु सहभागं कुर्यात्। संयुक्तराज्य अमेरिकायाम् आयोजयिष्यमाणात् संसदीयनिर्वाचनात् प्राक् डोनाल्ड ट्रम्प इत्येतस्य समस्याः समेधिताः। ध्येयं यत् एकेन न्यायालयेन गतदिने कथितं यत् चतुर्वर्षपूर्वं सञ्जातेषु निर्वाचनपरिणामेषु परिवर्तनारोपि
पूर्वराष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः न्यायालये उपस्थातुम् आह्वयिष्यते इति सम्भावना अस्ति। अत्रान्तरे न्यायालयेन ट्रम्प इत्येतस्य तत् वक्तव्यमपि निराकृतमस्ति यत् सः न्यायप्रक्रियया प्रतिरक्षितः अस्ति। अवधेयं यत् विधिगता प्रतिरक्षा एका विधिः न्यायगता स्थितिः अस्ति येन कोऽपि जनः संस्था वा न्यायविधेः उल्लङ्घनार्थम् उत्तरदायित्वेन नैव घोषयितुं शक्यते इति। चिली देशस्य पूर्वराष्ट्रपतिः सेबेस्टियन पिनेरा इत्यस्य उदग्रयानदुर्घटनायां मृत्युः अभवत्। उदग्रयानमेतत् पूर्वराष्ट्रपतिम् अन्यान् च त्रीन् जनान् स्वीकृत्य गच्छत् आसीत् यत् हि चिलीदेशस्य दक्षिणभागस्थितायाम् एकस्यां झिलिकायां पतितम्। सहायताकर्मिणः घटनास्थलं प्राप्य पूर्वराष्ट्रपतेः मृत्युं घोषितवन्तः। भारतेन अंडर-19 इति वयोवर्गीये विश्वचषकस्पर्धाक्रमिके निर्णायकचक्रे स्थानं सुनिश्चितम्। प्रतियोगितायाः रोमाञ्चके उपान्त्यचक्रे भारतेन क्रीडकद्वयस्य हानिपुरस्सरं दक्षिणाफ्रीकादलं पराजितम्। प्रथमं क्रीडता दक्षिणाफ्रीकादलेन 45-200 धावनाङ्काः अर्जिताः आसन्। तावत् भारतीयदलनायकस्य उदय सहारन इत्येतस्य अथ सचिनदासस्य अर्धशतकबलेन भारतस्य जयः नियतः। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।